घटाभेदः पटः इत्येवं रूपं स्यात्। अर्थात् घटप्रतियोगिकः भेदः पटः इत्येवं रूपे प्राप्ते घटपटयोः अभेदः आपतितो भवति। विशिष्टस्य पदार्थान्तरेण अभेदे विशेषणस्यापि पदार्थान्तरेण अभेदः आपतति। तस्मात् घटपटयोः अपि अभेदः प्राप्तः स्यात्। तच्च पूर्वपक्षः अत्यन्तम् अनिष्टं भवति इति कृत्वा भेदः स्वरूपम् इति वक्तुं न शक्यते इति सिद्धान्तिकः उच्यते। श्रीमद्भिः भेदस्य स्वरूपे अंतर्भावे स्वीक्रियमाणे यत्किंचित् प्रतियोगिक भेदस्यैव स्वरूपान्तर्भावः वक्तव्यः भेदमात्रस्य प्रतीत्यनारूढत्वात्। तथा च यत्किंचित् प्रतियोगिक भेदस्य स्वरूपे अंतर्भावे स्वीकृते पटक प्रतियोगिक भेदः स्वरूपे अंतर्भवति इति कृत्वा घटादीनां पटात्मतापत्तिः घटपटयोरभेदापत्तिः उक्ता। किन्तु तत्र भवतां शब्दतः एव घटपटयोः पटप्रतियोगिक भेदः घटः इत्युच्यमाने घटपटयोः भेदः कण्ठतः एव भवद्भिः उच्यते। यतोहि पटप्रतियोगिक भेदो नाम पटः प्रतियोगी यस्य सः पटप्रतियोगिकः। अत्र बहुव्रीहि समासो वर्तते। षष्ठ्यर्थे बहुव्रीहि समासः वर्तते। षष्ठ्यर्थश्च अभेदः नैव भवति। षष्ठ्यर्थः सम्बन्धः स च भेदनीयत एव भवति। तथा च पटः प्रतियोगी यस्य इत्युच्यमाने पटात् भेदः कण्ठतः एव उच्यते। अतः घटस्य पटात्मकत्वम् इति आपादयितुं न शक्यते। तत्र यथा चित्रगुः देवदत्तः इत्युच्यमाने न हि चित्रया गवा सह अभेदः देवदत्तस्य प्रतीयते। यतोहि यत्र बहुव्रीहि स्वीक्रियते समासो भवति बहुव्रीहि समासो भवति तत्र समस्यमान पदार्थात् अन्य पदार्थस्य भेदः अवश्यं भवत्येव। अन्य पदार्थे एव बहुव्रीहेः विधानात्। एवञ्च चित्रगुः इत्युच्यमाने चित्रया गवा सह देवदत्तस्य अभेदः चित्रगुर्देवदत्तः इत्युच्यते चेत् देवदत्तस्य अभेदः न प्रतीयते। किन्तु